ओम श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते लकारार्थप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र नवमः पाठः गतपाठः प्रवृत्तः। अस्मिन् नवमे पाठे सर्वादौ तावत् धातुसम्बन्धे प्रत्ययाः इति सूत्रे उदाहरणान्तरं यदुक्तं तदस्माभिः पठितं। सोमयाज्यस्य पुत्रो भविता इति, सोमयाजी अस्य पुत्रः भविता इति। तत्र सोमयाजी इत्यत्र णिनिः भवति भूते, परन्तु भविता इति तिङ्वाच्या क्रिया भवति भविष्यत्काले। अतः प्रकृते णिनिः यः प्रत्ययः अत्र विहितः वर्तते सः अपि अनद्यतनभविष्यत्काले एव भवति इति तत्र अस्माभिः विशेषः दृष्टः। अयं विशेषः तदेव धातुसम्बन्धे प्रत्ययाः इति सूत्रे यथा वसन्तदर्श इत्यत्र पठितः तद्वदेव अयमपि विशेषः दृष्टः अस्मिन् उदाहरणे। तत्र उक्तं सोमेन यक्ष्यमाणः यः पुत्रः तत् कर्तृकं भवनम् इति। तदनन्तरम् अग्रिमं सूत्रम् अस्माभिः आरब्धं। तत्र क्रियासमभिहारे लोट् लोटो हिस्वौ वाच तद्भ्वमोः इति पठितम्। अस्य सूत्रस्य अर्थविचारः अस्माभिः क्रियमाणः वर्तते। अत्र चत्वारि वाक्यानि भवन्ति। तत्र प्रथमं वाक्यं पौनः पुण्ये भृशार्थे च द्योते धातोः लोट् स्यात्, तस्य च हिस्वौ स्तः इति द्वितीयं वाक्यम्। अयं लोट् अयं हिस्वयोः विधानं तिङाम् अपवादः भवति इति तत्र उक्तं। तिङाम् अपवादः, अयं तिङाम् अपवादः इति। ततः तृतीयं वाक्यं प्रकृते एतौ च हिस्वौ, नाम यः लोटः स्थाने विहितौ भवतः, क्रमेण परस्मैपदात्मनेपदसंज्ञौ स्तः तिङ्संज्ञौ च। तत्र द्वितीयवाक्यात् तृतीयवाक्यं प्रति, प्रथमवाक्यात् द्वितीयवाक्यं प्रति च, प्रथमवाक्यात् द्वितीयवाक्यं प्रति अनुवृत्तिविशेषस्य ग्रहणात् तत्र तृतीयम् इदं वाक्यं सम्पन्नं भवति इति व्याख्यात्रा उक्तं। ततः तत्र प्रकृते चतुर्थवाक्यस्य निर्माणाय काचित् अवतरणिका व्याख्यायां पठिता, अथवा सूत्रस्य तत्र अन्ते यदुक्तं वाच तद्भ्वमो इत्येतस्मिन् विषये ईषदारम्भः कृतः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। तं पक्षमेव समग्रं पठामः। तौ च इत्यतः आरभ्य लोटो हिस्वौ इति द्वितीयवाक्ये तावत् क्रियासमविहारे लोड् इति प्रथमवाक्यात् लोड् इत्यनुवृत्तं स्थानषष्ठ्या विपरिणतं तृतीयं वाक्यं सम्पद्यते। तत्र हि लोटो हिस्वौ इति द्वितीयवाक्यात् हिस्वावित्यनुवृत्तं धर्मपरमाश्रीयते। तथा च लोडादेशौ हिस्ववद्भवतः इति लभ्यते। कौ भवतः इत्याकाङ्क्षायां पूर्ववाक्योपस्थितौ हिस्वाविधिगम्यते। ततश्च याविमौ तिङनन्तरभूतौ हिस्वौ उक्तौ तौ प्रसिद्धलोडादेशतिङन्तरभूतहिस्ववद्भवतः इति तृतीयं वाक्यं पर्यवस्यति। तृतीयस्य वाक्यस्य निर्माणं भवति। ततः अग्रे उक्तं तिङन्तर्भूतहिस्वयोस्तावत् क्रमात् परस्मैपदत्वम् आत्मनेपदत्वं तिङ्त्वं च प्रसिद्धम्। अतः प्रकृतौ हिस्वौ
क्रमात् परस्मैपदात्मनेपदसंज्ञौ स्तः तिङ्संज्ञौ च इत्यर्थः इति अर्थः एवं युक्त्या अत्र आश्रीयते। ततः तिङ्त्वात् पदत्वसिद्धिः इति। तदनन्तरं पठितं व्याख्यायां ननु वाचतद्भ्वमोः इति तद्भ्वमोः हिस्वादेशविकल्पविधिः अनुपपन्नः। नाम अयं हिस्वादेशः विकल्पेन अपेक्षितः वर्तते। कथयति लोडादेशभूतहिस्वयोस्तिङपवादतया लोटस्तद्भ्वमोः अप्रसक्तेः इत्यत आह इति कथयति। पुनः पठामि पङ्क्तिं ननु वाचतद्भ्वमोः इति तद्भ्वमोः हिस्वादेशविकल्पविधिः अनुपपन्नः लोडादेशभूतहिस्वयोः तिङपवादतया। नाम एतौ यौ लोडादेशभूतौ भवतः कौ हि इति स्वः इति च अपरः तयोः तिङपवादत्वम् अस्ति। यतः पूर्वम् उक्तं खलु सर्वलकारापवादः इति। पुनश्च सर्वलकारापवादः इति तु उक्तमेव, पुनः लोटः स्थाने एतौ एव भवतः इति चेत् तिङां तत्र अपवादभूतौ एतौ स्तः। कथयति लोटस्तद्भ्वमोः अप्रसक्तेः। तर्हि लोटः स्थाने त इत्येतस्य ध्वम् इत्येतस्य वा प्रसक्तिः न भवेत् खलु। अपेक्षिता तु सा अपि। सम्यक्। इत्यत आह तद्भ्वमोर्विषये त्विति। मूले पश्यन्तु तद्भ्वमोः विषये तु हिस्वौ वा स्तः। इदं मूले सूत्रे एव उक्तमस्ति वाच तद्भ्वमोः। अतः तद्भ्वमोः विषये विकल्पेन हिस्वौ भवतः। नाम त प्रत्यये परतः अपि च ध्वम् इति प्रत्यये च परतः न त इत्येतस्य स्थाने ध्वम् इत्येतस्य च स्थाने तत्र हिस्वौ इत्येतौ विकल्पेन भवतः इति उच्यते। इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे अस्य लकारार्थप्रकरणस्य 9मः पाठः प्रवृत्तः अभूत्। अधुना तावत् लकारार्थप्रकरणस्यास्य अस्मत्क्रमे तत्र 10मः पाठः आरब्धो भवति। तत्र अग्रे अधुना पठामः। कथयति तद्भ्वमोर्विषये त्विति। मूले तदुक्तमेव पठितमेव अस्माभिः। तद्भ्वमोर्विषये तु हिस्वौ वा स्तः। कथयति स्थानषष्ठीम् आश्रित्य लोडादेशतद्भ्वमोः स्थाने। नाम अत्र स्थानषष्ठी नास्ति। स्थानषष्ठी यदि अत्र आश्रीयेत तर्हि किं स्यात् इति उच्यमानं वर्तते। कथयति स्थानषष्ठीमाश्रित्य लोडादेशतद्भ्वमोः स्थाने हिस्वौ इत्यर्थः इति न भ्रमितव्यं। नाम तादृशः अर्थः अत्र नास्ति येन उक्तदोषः स्यात् इति। उक्तः कः दोषः? अवतरणिकायाम् उक्तं खलु। नाम तद्भ्वमोः इति तद्भ्वमोः हिस्वादेशविकल्पविधिः अनुपपन्नः। नाम सः विकल्पः न स्यादेव तर्हि। किन्तु कथयति विषयविषयीभावः षष्ठ्यर्थः। येनोक्तदोषः स्यात्। उक्तदोषः स एव यः पूर्वं व्याख्यात्र उक्तः अथवा अन्यः वा इति पश्यामः, पठामः अग्रे। कथयति किन्तु विषयविषयीभावः षष्ठ्यर्थः। विषयविषयीभावसम्बन्धः कश्चन वर्तते भवति खलु। तस्मिन् सम्बन्धे अत्र तादृशसम्बन्धे प्रकृते षष्ठी वर्तते तद्भ्वमोः इति। अस्तु तेन किं कथयति तथा च तद्भ्वमोर्विषये लोटः हिस्वौ पक्षे तद्भ्वमौ इति फलति इत्यर्थः। एवं खलु। तद्भ्वमोः विषये लोटः हिस्वौ इति भवतः पक्षे तद्भ्वमौ। नाम पक्षे त अपि च ध्वम् इति भवतः इति भावः। परन्तु तद्भ्वमोः विषये एव इदम् उच्यमानं वर्तते। एवं खलु। अस्तु सत्यम्। अन्यथा सर्वत्रापि नाम यदि स्थानषष्ठीं स्वीकुर्मः वाच तद्भ्वमोः नैव तद्भ्वमोः विकल्पेन हिस्वौ भवतः इत्यनेनैव खलु स्पष्टः वर्तते विषयः। तद्भ्वमोः स्थाने विकल्पेन भवति।
उक्तदोषः यः व्याख्यात्रा उक्तः खलु सः कः दोषः, सः अत्र ग्राह्यः। उक्तः यः दोषः अस्ति तस्य अपायाय प्रकृतिविषये सप्तमी विषय षष्ठी नैव किमिति अवयवावयवभावसम्बन्धमादाय षष्ठी प्रतिपाद्या इति विषये तथा प्राबल्यं न भाति। एवं खलु। अपि च स्थानषष्ठीम् आश्रित्य लोडादेशतद्ध्वमोः स्थाने एवं खलु। लोडादेशः ता इति भवत्येव खलु, ध्वम् इत्यपि भवत्येव खलु। तस्य स्थाने हिस्वौ भवेतां सूत्रे वा ग्रहणेन विकल्पस्तु भवत्येव खलु। लोटः हिस्वौ वा च तद्ध्वमोः इति व्याख्याता कथयति स्थानषष्ठीमाश्रित्य लोडादेशतद्ध्वमोः स्थाने हिस्वौ इत्यर्थः इति न भ्रमितव्यं येन उक्तदोषः स्यात्। किन्तु विषयविषयीभावः षष्ठ्यर्थः। तथा च तद्ध्वमोर्विषये लोटः हिस्वौ पक्षे तद्ध्वमो इति फलति। लोटः हिस्वौ तु एवमपि भवतः एव खलु। क्रियाव्यवहारे लोटः हिस्वौ वाचतद्ध्वमोः। यथा सूत्रे एव वाचतद्ध्वमोः इत्यनेन उक्ते सत्येव विकल्पेन तद्ध्वमो भवतः तत्पक्षे तद्ध्वमयुक्तं रूपमपि लप्स्यते, लोडयुक्तमपि रूपं लप्स्यते। अतः अयं पक्षः नाम विषयीभावसम्बन्धमादाय षष्ठ्याः प्रतिपादनविषयः यः अत्र उद्भावितः अस्ति तस्य प्राबल्येन प्रयोजनम् इति इतोपि चिन्तनीयम् अस्ति। भवतां श्रोतॄणां स्पष्टं चेत् तर्हि उत्तमम्। अग्रे कथयति। अग्रे विशेषः उच्यते। अत्र मध्यमपुरुषबहुवचनमेव तशब्दः गृह्यते। यद्यपि ता इति साक्षात् मध्यमपुरुषस्य बहुवचने लस्य आदेशत्वेन न भवति खलु। नाम लादेशेषु तत्र परस्मैपदेषु सिप्तस्थात् थ इति भवति। आत्मनेपदेषु था साथां ध्वम् इति भवति। तत्र तस्थस्थमिपान्तान्तन्तामः थ इत्येतस्य स्थाने त इति कश्चन आदेशः भवति। सः अत्र मध्यमपुरुषस्य बहुवचने यः भवति सः विवक्षितः वर्तते। तदेव कथयति। अत्र मध्यमपुरुषबहुवचनमेव तशब्दः गृह्यते। व्याख्यानात् ध्वंसाहचर्याच्च। एवं खलु। अत्र नाम क्व वाचतद्ध्वमोः इत्यत्र यः उक्तः वर्तते ता। अतः उभौ अपि एतौ द्वावपि एतौ मध्यमपुरुषस्य बहुवचनविषयौ एव इति समीचीनम्। अग्रे कथयति। ननु हिस्वयोः अनयोः मध्यमपुरुषैकवचनत्वस्य अपि अतिदेशात्। एवं खलु। हि अपि च स्व एतौ तु मध्यमपुरुषस्य एकवचनस्यापि अतिदिश्येते खलु। वनव अतिदेशात् युष्मत्सामानाधिकरण्ये एकत्वे च सत्येव हिस्वौ स्याताम्। युष्मत्सामानाधिकरणे नाम मध्यमपुरुषप्रसङ्गे एव अनयोः प्रयोगः स्यात्। एवं खलु। अपि च एकत्वे च सत्येव नाम एकत्वे एव स्याताम् एतौ। यतः हि इत्यपि एकवचनविषयः एव, स्व इत्यपि एकवचनविषयः एव, एकवचनेन सम्बद्धः विषयः एव इति भावः। एवं खलु कथयति। तथा च इमौ हिस्वौ सर्वेषां पुरुषाणां सर्वेषां च वचनानाम् इष्येते। एकवचने एव भवति, द्विवचने एकवचने एव भवति इति नास्ति, द्विवचने बहुवचने अपि भवति।
सर्वेषां पुरुषाणाम् अपि च प्रथमपुरुषे मध्यमपुरुषे उत्तमपुरुषे सर्वत्र भवतः एतौ आदेशौ इति भाष्यम् अनुपपन्नं। नाम तर्हि भाष्ये यदुक्तं सर्वेषु पुरुषेषु सर्वेषां स्थाने भवन्ति इति तत् कथं, तस्य कथं सङ्गतिः इति इत्यतः आह अतः कथयति किम् पुरुषैकवचनसंज्ञे त्विति इति मूले उक्तं खलु। तत्र पुरुषैकवचनसंज्ञे तु नानयोः अतिदिश्येते एवं खलु। नाम हि इति अपि च स्व इति मध्यमपुरुषस्य एकवचनस्य एव विषयः वर्तते इति एतादृशः अतिदेशः तु अत्र न क्रियते। व्याख्याता कथयति हिस्वयोः मध्यमपुरुषसंज्ञा एकवचनसंज्ञा च नातिदिश्यते इत्यर्थः। अनयोः अतिदेशोऽत्र नास्ति इति। कुतः इत्यत आह, नाम कथमुच्यते नातिदिश्येते इति इत्यत आह हिस्वविधानेन, मूले पश्यन्तु, हिस्वविधानसामर्थ्यात् इति। हिस्वविधानसामर्थ्यादेव एवं भवति। कथं तद् व्याख्याता इतोपि प्रतिपादयन्नस्ति। कथयति यदि हिस्वयोः मध्यमपुरुषैकसंज्ञे स्याताम्, मध्यमपुरुषः एकवचनं च यत्र भवति तत्रैव अनयोः आदेशः भवति इति स्यातां तर्हि युष्मत्सामानाधिकरणे एकत्वे च सत्येव लोटः हिस्वौ स्याताम्। अन्यत्र तु यथा यथं तिवाद्यादेशाः स्युः तथा सति लोटः हिस्वविधानम् अनर्थकं स्यात्। तर्हि लोटः हिस्वविधानं किमर्थं? तत्तु एवमपि सर्वत्र जायते एव खलु, यत्र यत्र निमित्तानि भवन्ति। अतः अनर्थकं सदिदं विधानं ज्ञापयति। सर्वेषु पुरुषेषु सर्वेषु वचनेषु च सत्सु सर्वस्यापि लोटः स्थाने एतौ आदेशौ भवतः। कथयति अतो न पुरुषवचनातिदेशत्यर्थः। अतः पुरुष तत्र अयमेव पुरुषः अपेक्षितः, इदमेव वचनमपेक्षितम् इत्यादि इति एतादृशी अपेक्षा प्रकृते नास्ति इति भावः। सम्यक्। तेनेति कथयति, तेन मूले उक्तं खलु। तेन इति व्याख्याता कथयति हिस्वयोः पुरुषवचन अतिदेशाभावेन क्रमात् परस्मैपदात्मनेपदसंज्ञालाभेन च इत्यर्थः। सकलेति मूले पश्यन्तु, सकलपुरुषवचनेभ्यः सकलपुरुषवचनविषये परस्मैपदेभ्यः हिः कर्तरि। व्याख्याता कथयति सकलपुरुषवचनविषये हिर्भवति, स च भवन् परस्मैपदेभ्यः एव कर्तर्येव भवति, न त्वात्मनेपदिभ्यः भावकर्मकर्तृषु इत्यर्थः। शेषात् कर्तरि परस्मैपदम् इत्युक्तेरिति भावः इति तत्र उच्यते। नाम सकलपुरुषवचनत्रये परस्मैपदिभ्यः एवं खलु, धातुभ्यः हिः, नाम परस्मैपदेभ्यः एव खलु हिः आगच्छति, सः तु परस्मैपदविषयः अस्ति हिः। कर्तरि एतौ आदेशौ भवतः इति भावः। अग्रे कथयति आत्मनेपदिभ्यः स्वः, नाम स्व इति आदेशः भावकर्मकर्तृषु भवति इति शेषः योजनीयः तत्र। व्याख्याता कथयति अनुदात्तङ्गितात्मनेपदं भावकर्मणः इत्यादि सूत्रविषयेभ्यः धातुभ्यः भावकर्मकर्तृषु लोटः स्व एव भवति इत्यर्थः। यद्भावे अपि वयं स्वं शृणुमः, अपि च कर्मणि अपि स्वं शृणुमः, एवं खलु। त्वं मया पठ्यस्व, त्वं मया बाधस्व, बाध्यस्व इति कर्मप्रयोगः। बाधस्व
अपि च तत्र बाधस्व एधस्व इत्यादयः तु कर्मप्रयोगः। अस्तु, व्याख्याते अनयोः अत्र क्रमात् परस्मैपद आत्मनेपदसंज्ञाविध्यभावे तु नाम एवं विधेः अभावे तु नाम विधिः यदि न स्यात् तर्हि तु लादेशत्वेन उभयोः परस्मैपदत्वात् कर्तरि एव परस्मैपदम् आत्मने कर्तरि एव परस्मैपदम् आत्मनेपदिभ्योऽपि स्यादिति भावः। अपेक्षितस्तु आत्मनेपद नाम स्व इति विधानम् तत्र भावे आत्मनेपदिभ्यश्च भावे एवं भावकर्मकर्तृषु एवं खलु अपेक्षितः इति भावः। कः? स्व इति आदेशः इति एतावान् विशेषः सैद्धान्तिकः अत्र वर्तते। याह्याहीति याति इत्येवम् उदाहरणानि अस्माभिः अग्रे पठिष्यन्ते। यतः पूर्वं सूत्रत्रयम् अस्माभिः इतोपि पठनीयं वर्तते। ततः ग्रन्थकर्त्रा उदाहरणानि अग्रे वक्ष्यन्ते। तानि उदाहरणानि ततः एव वयं द्रक्ष्यामः। आम्, अर्थः तु अयं बुद्धौ स्थापनीयः, स्वयमेव स्थापितः च भविष्यति। यतः अग्रिमं यत् सूत्रं वर्तते तत्र अस्य समग्रस्यापि सूत्रस्य अपेक्षा अस्ति। समीचीनम्। अस्तु, तर्हि अग्रे वयम् अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं भवति व्याख्याता तत्र क्षन्तव्य इङ्गितं करोति समुच्चये इत्युक्तवान्। तत्र मूले सूत्रं पश्यामश्चेत् समुच्चयेऽन्यतरस्याम् इति दृश्यते सूत्रम्। तत्र समुच्चये इति सप्तम्यन्तं पदं भवति। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं भवति। सम्यक्। तत्र व्याख्याता कथयति समविहार इति पदरहितं क्रिया लोट लोटो हिस्वौ वाचतद्भवमोः इति पूर्वसूत्रम् अनुवर्तते। समग्रं सूत्रम् अनुवर्तते। समविहारविषयः नात्र अनुवर्तते तावदेव। एवं खलु इति कश्चन अत्रत्यः विशेषः वर्तते। ततः अग्रे पश्यामः। व्याख्यातारं क्रियेतु लुप्तषष्ठी बहुवचनान्तं समुच्चये इत्यत्र अन्वयति। तदाह अनेकक्रियासमुच्चये द्योत्ये इति मूले पश्यन्तु सूत्रार्थम्। अनेकक्रियासमुच्चये द्योत्ये प्रागुक्तं वा स्यात्। पूर्वं यदुक्तं तद् विकल्पेन भवति। पूर्वं यदुक्तं तद् वयं जानीमः एव। कथयति अग्रे एवञ्च कारकसमुच्चयमाश्रित्य नास्य प्रवृत्तिः। कारकसमुच्चयम् आश्रित्य अस्य प्रवृत्तिर्न भवति। क्रियासमुच्चयमाश्रित्यैव प्रवृत्तिः भवति इति भावः। ततः अग्रे कथयति प्रागुक्तमिति व्याख्याता प्रागुक्तमिति धातोर्लोट् तस्य हिस्वौ कः सूत्रः नाम समुच्चयेऽन्यतरस्याम् इत्यनेन कः सूत्रार्थः अत्र सम्पन्नः भवति इति आहत्य अधुना कथयन् अस्ति। किं कथयति धातोर्लोट् तस्य हिस्वौ प्रसिद्धहिस्वधर्मकौ एवं खलु तद्ध्वमोर्विषये वा इत्युक्तमित्यर्थः। परन्तु समुच्चयार्थस्तु समुच्चयार्थस्तु अपेक्षितः एव।
समीचीनम् इति एतावान् विषयः वर्तते। एवञ्च क्रियासमुच्चयत्वेन गते सूत्रे यः विषयः उक्तः तस्य च यानि उदाहरणानि भवन्ति तानि सर्वाणि अपि उदाहरणानि अनुपदमेव अग्रे वक्ष्यन्ते। तानि वयम् अग्रे एव द्रक्ष्यामः। अतः इदानीम् अग्रिममपि सूत्रं वयं पठन्तः स्मः। यथा विध्यनुप्रयोगः पूर्वस्मिन् व्याख्याता तु यथा विध्यनुप्रयोगः इति एतावदेव कथयन् अस्ति। साक्षात् अव्यवहितम् अग्रिममेव सूत्रं वर्तते। सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः। यथा विधि इति अव्ययं भवति, अव्ययीभावसमासस्थं समासनिष्पन्नम् अव्ययम्। अनुप्रयोगः इति प्रथमान्तं भवति। पूर्वस्मिन् इति च सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। सम्यक्। ततः अग्रे कथयति क्रियासमविहारे इति। नाम क्रियासमविहारे लोट् इत्यस्मात् सूत्रात् अग्रे समुच्चयन्यतरस्याम् इति च लोड् विधि उक्तौ तयोः मध्ये यत् पूर्वसूत्रं द्वे विधिः उक्तौ खलु लोड् विधिः। एकः क्रियासमविहारे लोट् लोटौ हि सुवातिद्धोः इति एकं, समुच्चयन्यतरस्याम् इति च अपरं। तयोः मध्ये नाम एतद्विधिद्वये अथवा अनयोः द्वयोः विध्योः यत् पूर्वसूत्रं यत् प्राक्तनं सूत्रं वर्तते क्रियासमविहारे इति, तदेतत् पूर्वशब्देन परामृश्यते। क्व पूर्वस्मिन् इति। सम्यक्। तदाह आद्ये लोड् विधाने इति व्याख्याता कथयति विधिम् अनतिक्रम्य यथाविधि यस्याः प्रकृतेः लोड् विहितः तस्याः अनुप्रयोगः इति लभ्यते। तदाह लोड् प्रकृतिभूत एवेति मूले द्रष्टव्यम्। आद्ये लोड् विधाने लोट् प्रकृतिकभूत एव धातुः अनुप्रयोज्यः इति। प्राक्तनसूत्रेण लोड् तत्र पूर्वं लोड् विधायकसूत्रे यस्मात् धातोः लोटः विधानं कृतं भवति तस्य एव धातोः अनुप्रयोगः कर्तव्यः। धातोः अनुप्रयोगोऽपि अत्र भवति। अनुप्रयुक्तात् धातोः तु तिङः भवन्ति, तत्र च हिस्वौ इति आदेशौ न भवतः, सः अनुप्रयुज्यते तावदेव। व्याख्याता कथयति अत्रानुप्रयोगः पश्चात् प्रयोगः न तु अव्यवहितत्वं विवक्षितं। लुनीः लुनीः इत्येवं लुनातीति भाष्यप्रयोगात् लिङ्गात्। तत्र लुनीः लुनीः इत्यत्र हि इति आदेशः वर्तते। तर्हि लुनीः लुनीः इत्यत्र यः लुञ्छेदनिधातुः प्रयुक्तः स एव अत्र अनुप्रयुज्यते। नाम द्वित्वानन्तरं द्वित्वविधिरपि अत्र समारीष्यते, अग्रे समारीष्यते। द्वित्वानन्तरम् अत्र तस्य एव धातोः अनुप्रयोगः भवति। अतः लुनाति इति अनुप्रयुक्तः धातुः वर्तते इति भाष्यस्य प्रयोगः दृष्टः, व्याख्यातः अत्र स्मारितः। एतं प्रयोगमादाय एव अग्रे तत्र एतादृशानि नाम भाष्ये यथा उदाहरणं दत्तं, भाष्ये यथा प्रयोगः प्रदत्तः वर्तते, तादृशं प्रयोगं पुरस्कृत्य एवं विधम् उदाहरणमेव अग्रे प्रस्तौष्यति ग्रन्थकारः। सम्यक्। अतः अनुप्रयोगविषये अपि अत्र बुद्धौ स्थापनं। नाम लुनिः लुनिः इति लुनाति, लुनाति इति अनुप्रयोगः अस्ति। सम्यक्। ततः अग्रिमम् अपि अत्र सूत्रमधुना पठामः। ततः परम् अत्र उदाहरणानि यानि प्रदास्यन्ते तेषाम् उदाहरणानां विषये अपि वयं चर्चां करिष्यामः। सूत्रं भवति समुच्चये सामान्यवचनस्य इति। इदमपि साक्षात् अव्यवहितं
अग्रे विद्यमानं सूत्रं वर्तते अष्टाध्याय्याः। सम्यक्। तत्र कथयति व्याख्याता समुच्चय सामान्यवचनसेवनं समग्रमेव सूत्रं कथयति। अस्तु, आदौ वयं पदपरिचयं प्राप्नुमः, ततः अग्रे गच्छामः। समुच्चये इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तम् इदं पदं भवति। सामान्यवचनस्य इति षष्ठ्यन्तं, षष्ठीविभक्तेः एकवचनान्तं भवति। सम्यक्। व्याख्याता कथयति उच्यते अनेन इति वचनः। एवं खलु, सामान्यवाचिन इत्यर्थः। उच्यते अनेन इति वचनः सामान्यवचनस्य, तर्हि को अर्थः? सामान्यवाचिनः इति अर्थः भवति। कस्य? सामान्यवचनस्य नाम शब्दान्तरेण अथवा पर्यायशब्दं पुरस्कृत्य बोधयन्नस्ति। अर्थं सामान्यवचनस्य इति भावः। फलितमाह सामान्यार्थकस्य इति मूले पश्यन्तु। समुच्चये लोड् विधौ सामान्यार्थकस्य धातोः अनुप्रयोगः स्यात्। नाम समुच्चये सति लोड् विधौ अनुप्रयोगः उक्तः खलु। क्व? यथा विध्यनुप्रयोगः पूर्वस्मिन्। सामान्यार्थकस्य एव धातोः अनुप्रयोगः भवति इति व्याख्याता कथयति। तत् सनुच्चीयमान इति जातमस्ति मम पुस्तके, तत् सम्यक् कर्तव्यं। नू स्थाने मु इति तत्र योजनीयः। समुच्चीयमानक्रियासामान्यवाचिनः इत्यर्थः। एवं खलु। समुच्चये लोड् विधौ यस्य धातोः अनुप्रयोगः क्रियते सः सामान्यार्थवाचकः भवेत् इति भावः। तस्य सामान्यार्थकस्य तस्य चर्चा अग्रे भविष्यति। उदाहरणेषु वयं द्रक्ष्यामः। कथयति अनुप्रयोगादिति। मूले पश्यन्तु। अनुप्रयोगात् यथा यथं लडादयस्तिबादयश्च व्याख्याता कथयति अनुप्रयुज्यमानादित्यर्थः। नाम अनुप्रयुक्तः यः धातुः तस्मात् तु यथा यथं लडादयः तिबादयः च भवन्ति, तत्र तु हिस्वौ इति आदेशौ इत्येषः प्रसङ्गः नास्ति। सम्यक्। सद्यः सामान्यतया अर्थं शृण्वन्तः भवन्तु। अग्रे यथा उदाहरणानि आगमिष्यन्ति तथा एकैकस्यापि सूत्रस्य तत्र समन्वयनं कर्तव्यं। कस्य सूत्रस्य उदाहरणम् इदं भवति, कथं भवति इत्यादिकं तत् स्मरणं भविष्यति। अवशिष्टाः यदि संशयाः तर्हि तेऽपि पश्चात् वारिताः भविष्यन्ति। तत इति मूले कथयति खलु। ततः सङ्ख्याकालयोः पुरुषविशेषार्थस्य च अभिव्यक्तिः। सङ्ख्यायाः कालस्य पुरुषविशेषस्य च अभिव्यक्तिः भवति। कदा? यदा अनुप्रयुक्तात् धातोः यथा यथं लडादयः तिबादयश्च भवन्ति इति। तदा नाम तद् का तत्र सङ्ख्या विवक्षिता वर्तते, कः कालः, पुरुषविशेषः कः, मध्यमपुरुषः वा उत्तमपुरुषः वा प्रथमपुरुषः वा इति अपि स्फुटता भवति इति भावः। सम्यक्। व्याख्याता कथयति अनुप्रयुज्यमानधातुप्रकृतिक लडादिभिरित्यर्थः। हिस्वाभ्यां तु न सङ्ख्याकारकाभिव्यक्तिः। तथा च भाष्यं हिस्वान्तम् अव्यक्तपदार्थं तेन अपरिसमाप्तः अर्थः इत्यादि। एवं खलु। तत्र तु हि इति स्व इति आदेशस्तु एकवचने द्विवचने बहुवचनेपि अस्ति, मध्यमपुरुषे उत्तमपुरुषे प्रथमपुरुषे वा चापि अस्ति। तेन तु सङ्ख्यादीनाम् अभिव्यक्तिर्न जायते, परन्तु अनुप्रयुक्तात् तु भविष्यति। अतः तत्र तु हिस्वादेशयोः प्रसङ्गः अथवा विधानं नास्ति। अनुप्रयुज्यते इति तु उच्यते, यथा विध्यनुप्रयोगः पूर्वस्मिन् इति तु उक्तम्। अग्रे कथयति क्रियासंविहारे द्वे वाच्ये इति वार्तिकं द्विरुक्तप्रक्रियायां व्याख्यातम्। एवं खलु।
तद्धितप्रकरणोत्तरं द्विरुक्तप्रकरणमस्माभिः पठितमासीत् तत्र इदं एतस्य वार्तिकस्य व्याख्यानं कृतम् इति भावः। एवं खलु। अग्रे कथयति इदमाद्यसूत्रविहितलोडन्तविषयमिति भाष्ये स्पष्टम्। आद्यसूत्रविहितलोडनं क्रियासंव्यवहारे लोडलोडौ एवं खलु तद्विषयं किमिदं समुच्चये सामान्यवचनस्य इति। तद्विषयं न क्रियासमविहारे क्रियासमविहारे इति यः अयं विषयः तद्विषये कथयन्नस्ति व्याख्यातः। नाम इदम् आद्यसूत्रविहितलोडन्तविषयम् अस्ति इति भाष्यकारेण भाष्ये स्पष्टीकृतमस्ति इति भावः। सम्यक्। इति एतावत् पर्यन्तम् उदाहर्तव्यानि सन्ति यानि उदाहरणानि अग्रे तेभ्यः एवं तेषाम् उदाहरणानां कृते अथवा तेषाम् उदाहरणानां ये नियमाः भवन्ति अथवा तत्तदुदाहरणसम्बद्धाः ये विशेषाः भवन्ति विशेषः अत्र उक्तः। सम्यक्। अग्रे कथयति क्रियासमविहारे लोटमुदाहरति। क्रियासमविहारे तदेव यत् प्रथमं सूत्रम् अस्माभिः पठितम् एतावता अस्माभिः प्रकृते क्रियासंविहारे लोटलोटो हि सोवाच तद्भूमोः समुच्चयेन्यदर्शयां यथा विध्यनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य इति सूत्रचतुष्टयं पठितम्। अतः अस्मिन् सूत्रचतुष्टये तत्र प्रथमं यत् सूत्रं वर्तते तत् सूत्रविशेषः अत्र इदानीम् अग्रे पठ्यते। एवं खलु। तत् सूत्र उदाहरणविशेषः अथवा उदाहरणानि अत्र पठ्यन्ते इति भावः। लोटमुदाहरति या ह्या हीति यातीति इति अस्ति। कथयति भाष्ये इति शब्दस्य दर्शनादिति भावः। भाष्यस्य उदाहरणम् उक्तं खलु पूर्वं लुनीहि लुनीहि लुनातीति अतः या हि यातीति या हि याहीति याति। ओहो परन्तु पूर्वं व्याख्यात्रा किमुक्तं लुनीहि लुनीहि इति एव अयं लुनातीति भाष्ये प्रयोगलिङ्गः। अस्तु सः तत्र विवरणविषयः। अस्तु तर्हि भाष्ये इदमपि उदाहरणम् अस्ति इति भाति इति व्याख्यातुः विवरणेन भाति। किं या हि याहीति याति। एवं खलु। अस्तु तर्हि प्रकृते पश्यन्तु या हि इति क्रियासमविहारे लोट् जातः। एवं खलु तस्य लोटः स्थाने हि इति आदेशः जातः। क्रियासमविहारे लोटौ वाच क्रियासमविहारे लोटो हिस्वौ वाच तद्ध्वमो तस्य लोटः स्थाने हि इति आदेशो जातः ताविषये ध्वं विषये च विकल्पेन भवतः ताविषयश्चेत् तत्र हि इति विकल्पेन भविष्यति। परस्मैपदपक्षे ध्वम् इति चेत् तस्य स्थाने स्व इति अस्ति चेत् तस्य नैव लोटि मध्यमपुरुषस्य एकवचने स्व इति अस्ति चेत् तस्य स्थाने नैव लोट् इति यदि अस्ति तर्हि तस्य स्थाने स्व इति विकल्पेन भविष्यति पक्षे हिस्वौ। एवं खलु। तर्हि तत्र तु वाच तद्ध्वमोः नैव सम्यगेव मया पूर्वं सम्यगेव उच्यमानमस्ति। ध्वमि अर्थात् बहुवचने लोटः स्थाने ध्वं स्व इति आदेशः विकल्पेन भविष्यति पक्षे ध्वम् इत्यपि भविष्यति इति भावः। समीचीनं। मूले कथयति पुनः पुनः अतिशयेन वा यानं ह्यन्तस्य अर्थः या हि इति याति इत्यत्र या हि इति ह्यन्तः यावान् भागः नाम हि अन्ते यस्य ह्यन्तः यावान् भागः तस्य पुनः पुनः अतिशयेन वा यानं नाम गमनं या प्रापणे गमनार्थकः एव धातुः यानं ह्यन्तस्य अर्थः व्याख्यातः ह्यन्तस्य या हि इत्यस्य इत्यर्थः। अग्रे कथयति एककर्तृकं वर्तमानं यानं याति इत्यस्य तर्हि या हीति याति इत्यत्र याति इति यद् वर्तते तेन किम् अवगम्यते एककर्तृकं वर्तमानं यानं
संख्या ज्ञायते तेन अनुप्रयुक्ता तत्र अनुप्रयोगः अपि केन यथा विध्यनुप्रयोगः पूर्वस्मिन् इत्यनेन स्पष्टः भवति क्रियासमुच्चये विकल्पेन इति यदुक्तं तस्य तु कदाचित् अग्रे उदाहरणं दीयेत अस्तु एककर्तृकं यानं यातीत्यस्य व्याख्याता कथयति याति इति यानकर्तुः तदेकत्वस्य च प्रतीतेरित्यर्थः अस्तु अग्रे कथयति तत्र इति शब्दः कुतः पठ्यते या हीति याति कथयति अभेदान्वये इति मूले पश्यन्तु इति शब्दस्तु अभेदान्वये तात्पर्यं ग्राह्यति इति व्याख्याता कथयति तथा च पुनः पुनः अतिशयेन वा यद्यानं यानं नाम गमनं तदात्मकम् एककर्तृकं वर्तमानं यानमित्यर्थः इति यदा याति इति अनुप्रयुक्तस्य याहि याहि इत्यत्र च प्रयुक्तस्य धातोः अभेदेन अन्वयः स्वीक्रियते तर्हि याहि यातीति याहि याहीति यातीत्यस्य कः अर्थः पुनः पुनः अतिशयेन वा यद्यानं तदात्मकम् एककर्तृकं वर्तमानं यानं नाम वर्तमानं गमनम् इति बोधः एतेन उदाहरणेन जायते इति भावः अग्रे कथयति तिङन्तेषु सर्वत्र क्रियाविशेष्यकः एव बोधः इति सिद्धान्तादेव उक्तिः व्यापारविशेष्यकशाब्दबोधः भवति वैयाकरणानान्वये तदेव फलव्यापारयोर्धातुराश्रये तिङस्मृताः फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणम् इत्यादौ उच्यते फलव्यापारयोर्धातुः इति तु वयं कारकादारभ्य पठन्तः स्मः कारकप्रकरणादारभ्य नाम धातोः अर्थद्वयं भवति तत्र फलव्यापारयोर्धातुराश्रये फले प्रधानं व्यापारः तिङर्थस्तु विशेषः नाम व्यापारः मुख्यः भवति व्यापारमुख्यविशेष्यकशाब्दबोधः अस्माकं वैयाकरणानां मते भवति अतः तदेव तिङन्तेषु सर्वत्र क्रियाविशेष्यकः एव बोधः क्रिया नाम व्यापारविशेष्यक एव बोधः इति सिद्धान्तादेव मुक्तिः अतः वर्तमानं यानं नाम वर्तमानं गमनं वर्तमानगमनक्रियाविशेषः एव अत्र मुख्यतया बुध्यते याहि इति याति इत्यनेन इति भावः एवं खलु अग्रे कथयति एवमिति मूले उक्तं खलु एवं यातः यान्ति अर्थात् यातः इत्यत्र उदाहरणं भवति याहि इति यातः द्विवचने अत्रापि तसः स्थाने तत्र हि इति आदेशः एव भवति तस्य द्वित्वं भवति एवं खलु केन क्रियासंविहारे द्वे वाच्ये अपि च तत्र यथा विध्यनुप्रयोगः पूर्वस्मिन् इत्यनेन तत्र अनुप्रयोगः तस्य एव धातोः भवति यः याहि इत्यत्र उक्तः भवति इति भावः बहुवचने यान्ति इति उक्तं खलु मूले व्याख्याता याहि इति यान्ति इत्यादि सकलपुरुषवचनेषु उदाहार्यमिति भावः याहि इति यान्ति मध्यमपुरुषे याहि इति यासि मध्यमपुरुषस्य द्विवचने याहि इति याथः बहुवचने याहि इति याथ उत्तमपुरुषस्य एकवचने याहि इति यामि याहि इति यावः याहि इति यामः अग्रे कथयति व्याख्याता याहि इति ययौ लिटः उदाहरति एवमेव अस्य अन्येषु वचनेषु अन्येषु च पुरुषेषु अपि उदाहार्यम् अग्रे कथयति याहि इति याता अत्रापि याहि नाम तदेव एतद् लुटः उदाहरणं दत्तं प्रतिलकारम् एवं याहि इति यास्यति लृटः याहि इति यातु लोटः सम्यक् कथयति लोणमध्यमपुरुषबहुवचनतादेशविषये लोटः हि भावविकल्पः उक्तः एवं खलु कुत्र तत्रैव सूत्रे हिस्वौ वाचतध्वमोः एवं खलु अतः लोण्मध्यमपुरुषबहुवचनतादेशविषये लोटः हि भावविकल्पः उक्तः तर्हि तत्र कथयति वाचतध्वमोः इति एवमेव
अस्तु अग्रे गच्छति। तथा हि तत्र हि भावपक्षे याहीति यूयं यात इति सिद्धवत् कृत्य अभावपक्षे आह नाम याहीति याता यूयम् इति तु भवत्येव इति सिद्धवत् कृत्य अभावपक्षे नाम हि इति अभावपक्षे कथयति किम् यातयातेति यूयं याता मूले यातयात इति यूयं यात यतः वाच तद्ध्वमोः इत्युक्तं खलु तद् बुद्धौ स्थापनीयं तन्न विस्मर्तव्यम् एवं खलु याहीति अयात् इति लङः उदाहरणमस्ति याहीति यायात् आशीर्लिङ्गः लुङ्याः याहीत्ययासीदिति मूले पश्यन्तु याहीति अयासीत् एवं द्विवचनं बहुवचनं मध्यमपुरुषः उत्तमपुरुषः उत्तमे मध्यमे उत्तमे चापि प्रथमपुरुषः मध्यमपुरुषः क्षन्तव्यः प्रथमपुरुषः क्षन्तव्यः एकवचनं द्विवचनं बहुवचनं च ज्ञेयं क्व मध्यमपुरुषे द्विवचने अपि मध्यमपुरुषे मध्यमपुरुषे उत्तमपुरुषे अपि प्रथमपुरुषे तु अस्ति एव एवं खलु अग्रे कथयति लृञ् उदाहरति अयास्यद्वेति मूले अयास्यद्वा अर्थात् याहीत्ययास्यदिति लृञ् रूपं लृञ् इदं रूपं भवति इति भावः सम्यक् अग्रे कथयति यास्यति वा इति पाठे लृटि उदाहरणं मूले यास्यति इति अपि क्वचित् दृश्यते इति एषः कथयति परन्तु क्रमानुरोधेन तु लृङः एव विषयः युज्यते अतः इतः पूर्वं लुङ् इति उदाहृतः खलु अतः क्रमस्तु न विवक्षितः क्रमस्तु अत्र न विवक्षितः कथञ्चिदपि न अनेनैव क्रमेण गन्तव्यम् इति नास्ति सम्यक् सन्दर्भानुसारं विवक्षानुसारं प्रयोगानुसारम् इदं प्रयोक्तुं शक्यते इति भावः ततः पक्षे ध्वं विषये स्वादेशाभावपक्षे इत्यर्थः एवं खलु यतः वाच तद्ध्वमोः इत्युक्तं खलु तर्हि कथि ध्वं विषये स्वादेशाभावपक्षे तदेव ध्वं विषये पक्षे इति मूले उक्तं खलु इदानीं तादृशः धातुः स्वीक्रियमाणः वर्तते तत्र ध्वं श्रूयते इति भावः तत्र मूले अस्ति खलु व्याख्याता इङ्गितं करोति यूयम् अधीध्वमिति मूले पश्यामः अधीध्वम् इति यूयम् अधीध्वं वाच हिस्वौ लोटो हिस्वौ वाच तद्ध्वमोः एवं खलु व्याख्याता इति लोण् मध्यमपुरुष बहुवचनम् एवं खलु अधीध्वम् इति यूयम् अधीध्वम् क्वोक्तमिदं ध्वं विषये पक्षे ध्वं विषये स्वादेशाभावः स्व इति आदेशः यस्मिन् पक्षे न भवति अन्यथा स्व इति आदेशः सर्वत्र तत्र ज्ञेयः एवं खलु यथा याहीति याति याहीति सर्वत्र दृष्टं खलु तद् स्वान्तं तत्र सर्वत्रापि द्रष्टव्यमिति भावः एवं खलु तत्र अधि उपसर्गपूर्वकस्य लोटि अधीष्व इति अधीध्वम् इति बहुवचने परन्तु अधीते इति अधीष्व एवं रूपाणि पूर्वमत्र सर्वाणि ज्ञेयानि याहि वत् ततः एतावत्पर्यन्तमत्र प्राप्तव्यम् एवं खलु
अधीयाते अधीयाते इति अधीष्व अधीयेते अधीयेते इति अधीष्व अधीष्व नाम तद् स्वपक्षे उच्यमानमस्ति अधीशे अधीशयति अधीष्व अधीयाते अधीयाथे इति अधीष्व उत्तमपुरुषस्य एकवचने चेत् अधीये अधीये इति अधीष्व सम्यक् व्याख्याता तत्र कथयन्नस्ति अग्रे उदाहरन्नस्ति परन्तु धात्वन्तरम् आदाय कथयति भावकर्मणोऽस्तु भूयस्व भूयस्व इति भूयते एवं खलु भूयस्व भूयस्व इति भूयते इति वा अथवा भूयते भूयते इति भूयस्व इति वा यतः क्रियासंव्यवहारे लोट लोटौ हिस्वौ लोट लोटः न लोटः हिस्वौ इति भवतः लोट विधीयते यदि हाँ लोट सत्यं सत्यं सम्यक् सम्यक् अनैव पूर्वमेव उदाहरणानि अशुद्धानि उक्तानि अधीते अधीते इति अधीयस्व इति न न न न तथा न स्व इति आदेशः भवति खलु तर्हि लटि अपि स एव भविष्यति अधीष्व अधीष्व इति अधीते इति वक्तव्यं सम्यक् अधीष्व अधीष्व इति अधीयाते अधीष्व अधीष्व इति अधीयते अधीष्व अधीष्व इति अधीशे एवम् उत्तमपुरुषे वर्तमानलकारे अधीष्व अधीष्व इति अधीये एवं रीत्या वक्तव्यानि सम्यक् अतः व्याख्यातः सम्यक् उक्तं भूयस्व भूयस्व इति भूयते पच्यस्व पच्यस्व इति पच्यते इत्युदाहार्यं सम्यक् सम्यक् अहमेव भ्रान्तः आसम् भवति इति मूले तु स्पष्टमुक्तमेव खलु अधीध्वम् अधीध्वम् इति अधीध्वं तत्र विकल्पेन स्व इति भवति ध्वमः विषयः अतः पक्षध्वमपि भवति इति भावः तर्हि पक्षे कथम् अधीस्व अधीष्व अधीष्व इति अधीध्वम् इति पक्षे भविष्यति नाम पक्षे नाम यस्मिन् पक्षे स्वादेशः भविष्यति इति भावः अस्तु इति अस्माभिः क्रियासंव्यवहारे लोटो लोटौ इति सूत्रस्य यथाविध्यनप्रयोगपूर्वस्मिन् इति सूत्रस्य उदाहरणानि दृष्टानि वर्तन्ते तावता ततः कथयति समुच्चये सामान्यवचनस्य इत्यपि खलु सूत्रं पूर्वं पठितम् आम् समुच्चयेन्यतरस्याम् अनेकक्रियासमुच्चये द्योते प्रागुक्तं वा स्यात् इति यदुक्तमस्ति तद्विषये तु चर्चा कर्तव्या अस्ति क्रियेत कदाचित् अग्रे अस्तु व्याख्यातः कथयति समुच्चये सामान्यवचनस्य इति सूत्रं पठितं खलु समुच्चये लोड् विधौ सामान्यार्थकस्य धातोः अनुप्रयोगः स्यात् इति खलु उक्तम् तत्र कथयति व्याख्यातः अथ समुच्चये सामान्यवचनस्य इत्यस्य उदाहरति समुच्चये इति मूले पश्यन्तु समुच्चये तु सक्तून् पिबधानाः सक्तून् पिब धानाः खाद खादेत्यभ्यवहरति सक्तून् पिब धानाः खाद अभ्यवहरति समुच्चये सामान्यप्रयोगस्य इति खलु क्षन्तव्यं समुच्चये सामान्यवचनस्य अपि च समुच्चयान्यतरस्याम् इत्यपि एकं सूत्रं पठितमस्ति अस्माभिः क्रियासमुच्चये द्योते प्रागुक्तं वा स्यात् विकल्पेन स्यात् इत्युक्तं खलु अस्तु परन्तु सामान्यार्थकस्य धातोः अनुप्रयोगः इति एषः विषयः अवगन्तव्यः वर्तते तन्मूले द्रष्टव्यं किं तदेव उदाहरणं सक्तून् पिब धानाः खाद क्षन्तव्यं खाद इति नास्ति स्वाद खलु स्वादधातुः पूर्वं पठितः अस्ति खलु अस्माभिः धानाः स्वाद इत्येव किल अत्र उदाहरणं स्वाद इत्येव किल खाद इति तु नास्ति किल खाद इति दृश्यते परन्तु अत्र तु स्वादनं व्याख्यायामपि स्वादनम् इति दृश्यते एवं खलु अस्तु पश्यामः स्वाद इत्येव स्वीकुर्मः समुच्चये इति क्षन्तव्यं मूले सक्तून् पिब धानाः स्वाद व्याख्यातः कथयति स्वाद मूले पुनः पठामः समग्रं पठामः समुच्चये सक्तून् पिब धानाः स्वाद इत्यभ्यवहरति नाम सक्तून् पिब धानाः स्वाद
इति तु समुच्चयविषयः वर्तते। समुच्चयन्यत्रस्याम् इत्यनेन च प्रागुक्तं विकल्पेन स्यात्। नाम क्रिया समुच्चये प्रागुक्तं विकल्पेन स्यात्। तस्य विषयः अत्र सद्यः न चर्च्यमानः अस्ति, पश्यामः। समुच्चयः तु अस्ति। तत्र समुच्चयः नाम समुच्चये लोड् विधौ। तत्र समुच्चयः नाम क्रियासमुच्चयः एव खलु विवक्षितः। पश्यामः, व्याख्यातारं पश्यामः। अभ्यवहरति इति कथयति। पानं द्रवद्रव्यस्य सक्तून् पिब, तत्र सक्तूनां पानम् अस्ति खलु, द्रवद्रव्यस्य कथयति। दन्तसम्मर्दनं विना भक्षणम्, एवं खलु। स्वादनं तु कठिनद्रव्यस्य चर्वणम्, वस्तुतः खादनमिति भवेत्। मूले अपि यत्रापि खादनं, वस्तुतः पाठान्तरं खादनम् इत्येव अस्ति बहुत्र, एवं खलु। खादनं तु कठिनद्रव्यस्य चर्वणम्। तयोः सामान्यरूपम् अभ्यवहरणं, यथा कथञ्चित् भक्षणात्मकत्वात्। भुजपालनाभ्यवहारयोः इत्यादि धातुपठनवेलायाम् अभ्यवहार इति शब्दस्यापि अर्थः अस्माभिः दृष्टः खलु, एवं खलु। अतः प्रकृते सामान्यस्य प्रयोगस्य यस्य धातोः अत्र प्रयोगः कृतः वर्तते सः अभि उपसर्गपूर्वकस्य अपि च अव इति उपसर्गद्वयपूर्वकः हर धातुः, क्षन्तव्य हृहरणे इति धातुः अत्र प्रयुक्तः दृश्यते। इदञ्च समुच्चये सामान्यवचनस्य इत्येतस्य उदाहरणमपि अत्र सम्पन्नं भवति इति, एवं खलु। तत्र समुच्चयेन तद् अनेकक्रियासमुच्चयः। अत्र अनेकक्रियासमुच्चयः कः? पान एका क्रिया अस्ति, खाद अथवा स्वादन अपरा क्रिया वर्तते, एवं खलु। अग्रे कथयति, ततः पूर्वं व्याख्यातः मूले कथयति। अत्र नैव अन्नं भुङ्क्ष्व दाधिकम् आस्वादय इति अभ्यवहरते। पुल्लिङ्गे नाम आत्मनेपदप्रयोगः एषः वर्तते। अन्नं भुङ्क्ष्व इति एका क्रिया वर्तते, दाधिकम् आस्वादय, आस्वादनक्रिया अपरा वर्तते। अत्रापि क्रिया समुच्चयः वर्तते। अतः क्रियासमुच्चये प्रयोगे सामान्यवचनस्य प्रकृते अनुप्रयोगः भवति। तर्हि सामान्यवचनः अत्र अभ्यवहारपरकः एव वर्तते, अथवा अभ्यवहारपरकं क्रियापदमेव अत्र सामान्यवचनत्वेन स्वीक्रियते। तच्च अभ्यवहरते इति भवति, एवं खलु। ततः अग्रे मूले उक्तं तद्ध्वमोऽस्तु पिबत खादत इत्यभ्यवहरत, एवं खलु। इति उदाहरणं तपक्षे एव अस्ति, नाम मध्यमपुरुषस्य एकवचनविषये इदं वर्तते। तत्रापि यस्मिन् पक्षे हि इति न भवति, हि इत्येतस्मिन् पक्षे तत्र उदाहरणानि सन्ति, तानि मूलेन उक्तानि सन्ति, तानि अपि वक्तव्यानि, एवं खलु। तद्ध्वमोऽस्तु पिबत खादत इति अभ्यवहरत, एवं खलु। वाच तद्ध्वमोः इत्युक्तं खलु, विकल्पेन अयमादेशः भवति इति भावः। ध्वमः पक्षे कथयति, भुङ्ध्वम् आस्वादयध्वम् इति अभ्यवहरध्वम् इति ध्वमः पक्षे चर्चा अस्ति। ततः पक्षे हिस्वाविति मूले तदेव पक्षे हिस्वौ कथयति। त्वध्वमोर्विषये कदाचित् हिस्वादेशो पक्षे भवतः इत्यर्थः। कथयति पिब खाद इति अभ्यवहरथ इत्युदाहरणं। पिब खाद इति हि इति जातश्चेत् तस्य श्रवणं न भवति, हेर् लुक् इत्यनेन लुक् भवति इति भावः। हेर् लुक् इत्येतस्य तु अत्र उपस्थितिः भविष्यत्येव, सम्यक्। अत्र इत्यतः अग्रे द्रक्ष्यामः
चतुर्णामपि उदाहरणानाम् अस्माभिः अत्र स्पर्शः चतुर्णामपि सूत्राणां स्पर्शः कृतः। अग्रे इतोपि विशेषाः सन्ति, तान् विशेषान् वयम् अग्रिमपाठे पठिष्यामः। अद्यतनपाठः तावदत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च लकारार्थप्रकरणस्यास्य अयम् अस्माकं क्रमे तत्र दशमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।